अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। लाओ पीपुल्स डेमोक्रेटिक रिपब्लिक इत्यस्य विदेशमन्त्री थोंगसावन फोमविहाने इत्यस्य भारतयात्रा। प्रथमवारं भारतं प्राप्तः फोमविहाने इत्यसौ दशमक्रमिके भारत लाओ पीडीआर संयुक्तायोगस्य उपवेशने कुर्यात् सहभागिताम्। लेबनान देशेन हिजबुल्लाह इस्राएल इत्यनयोः मिथः आंशिकयुद्धविरामपरा कृता घोषणा। डोनाल्ड ट्रम्प इत्यस्य आग्रहकथनं यत् संयुक्तराज्यामेरिका देशः कुर्वन् अस्ति संघर्षविरामार्थं मध्यस्थताम्। पश्चिमबङ्गालराज्ये लक्ष्मीर् भण्डार इत्याख्यायाः योजनायाः नाम्ना विहितः आसीत् व्यापकभ्रष्टाचारः। मुख्यमंत्री शुभेन्दु अधिकारी इत्यसौ ममता बनर्जी इत्येतां विरुध्य योजनायाः धनलुण्ठनपरां गम्भीरारोपं ख्यापितवान्। देशस्य विभिन्नभागेषु परिवर्तमानः अस्ति ऋतुः। उत्तरपश्चिमवर्तिनः भारतस्य अनेकेषु स्थानेषु झञ्झावातपरा नारङ्गवर्णीया सञ्चेतना। द्वित्रदिनेषु केरलं राज्यस्य तटं यावत् प्राप्नुयात् झञ्झावातः। भारत इंग्लैंड इत्यनयोः देशयोः महिला क्रिकेट दलयोः मिथः त्रिस्पर्धान्वितायाः T20 श्रृङ्खलायाः तृतीया अन्तिमा च स्पर्धा अद्य टाण्टन् इत्यत्र। उभयोः दलयोः दृष्टिः विजयश्रियम् अवाप्तुं स्यात्। लाओ पीडीआर इत्येतस्य उपप्रधानमन्त्री अथ विदेशमन्त्री थोंगसावन फोमविहाने इत्यसौ भारतयात्रायामस्ति। तस्य एषा भारतं प्रति प्रथमा आधिकारिकी यात्रा अस्ति। यात्रावधौ असौ विदेशमन्त्रिणा डॉ एस जयशंकरेण साकं भारत लाओस इत्यनयोः देशयोः संयुक्तायोगस्य दशमक्रमिकस्य उपवेशनस्य सः अध्यक्षतां कुर्यात्। एतेन हि उपवेशनेन भारत लाओस देशयोः मिथः दीर्घकालिकेभ्यः मैत्रीपूर्णसम्बन्धेभ्यः नवीना गतिः मिलेत् इत्यस्ति आशा। म्यांमार देशस्य राष्ट्रपतिः यू मिंग आंग ह्लाइंग इत्यसौ भारतस्य आधिकारिकयात्रायामस्ति। यात्राक्रमे ह्यः असौ नवदिल्लीस्थिते हैदराबाद हाउस इत्यत्र प्रधानमन्त्रिणं नरेन्द्रमोदिनं मिलितवान्। प्रधानमन्त्री नरेन्द्रमोदी च राष्ट्रपतेः ह्लाइंग इत्यस्य स्वागतं सोत्साहं विहितवान्। मेलनक्रमे नेत्रोः मिथः अनेकेषु विशेषप्रकरणेषु चर्चा समभवत्। अत्र हि द्विपक्षीयसम्बन्धानां दृढीकरणं विभिन्नानि रणनीतिकप्रकरणानि सम्मिलितानि सन्ति इति। म्यांमार राष्ट्रपतेः यू मिन आंग ह्लाइंग इत्यस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः च मिथः जातं मेलनक्रमम् आलक्ष्य विदेशसचिवः विक्रममिस्री इत्यसौ वार्ताहरसम्मेलनं सम्बोधितवान्। असौ संसूचितवान् यत् देशयोः मिथः केषु प्रकरणेषु सहमतिः समभवत् इति। This morning, the Prime Minister and the President of Myanmar held detailed talks on the entire gamut of bilateral issues, which covered our trade and economic ties, our defense and security related issues, border management, development assistance, cultural exchanges, as well as the regional situation. And both sides expressed an interest in forging closer cooperation, particularly in the areas of trade and investment, in development cooperation, in health, in education, in energy, and in some areas related to advanced technology, for instance, artificial intelligence and the space sector. तत्रैव प्रधानमन्त्री मोदी देशयोः मिथः प्रवर्तमानाः परियोजनाः यथा शीघ्रं पूर्णाः कर्तुं वचनविशेषं ख्यापितवान्। सहैव सुरक्षादिप्रकरणेषु उन्मादः कथमपि न जायेत इत्यपि प्रधानमन्त्री मोदी सुनिश्चितवान्। म्यांमार राष्ट्रपतिः च स्वीकृतिपुरस्सरं देशयोः मिथः सम्बन्धानां दृढीकरणार्थं सहयोगार्थं परिष्करणार्थं च रुचिम् अभिव्यक्तवान्। Both sides underlined the importance of connectivity
for people-to-people contacts and agreed to work as quickly as possible towards the completion of the Kaladan multimodal transit transport project, as well as the Kalewa Yaji segment of the India-Myanmar-Thailand trilateral highway. The Prime Minister reaffirmed India's support for the sovereignty and territorial integrity of the Republic of the Union of Myanmar, and both sides underscored the importance of preventing the misuse of sovereign territory for activities inimical to their security interests. And the President of Myanmar, in particular, reiterated the assurance that Myanmar's territory would not be permitted to be used against India's security interests. भारत ऑस्ट्रेलिया देशयोः रक्षामन्त्रिणोः मिथः द्वितीयक्रमिकः द्विपक्षीयः रक्षासंवादः गतदिने नवदिल्ल्याम् आयोजितं गतः। एतस्य महत्त्वपूर्णोपवेशनस्य सहाध्यक्षतां भारतस्य रक्षामन्त्री राजनाथसिंहः, ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्री रक्षामन्त्री च रिचर्ड माल्स इत्यसौ अकुरुताम्। उपवेशने उभयोः पक्षयोः प्रतिनिधिमण्डलाभ्यां रक्षानिर्माणक्षेत्रे संयुक्तरूपरेखायाः विकासस्य, हिन्दप्रशान्तक्षेत्रगतसहयोगितायाः च नूतनावसरेषु विस्तृता चर्चा कृता। एतस्य उपवेशनस्य उद्देश्यं देशयोः मिथः रणनीतिकरक्षासहयोगानां दृढीकरणमस्ति इति। उपवेशने सहभागितायाः पूर्वम् ऑस्ट्रेलिया देशस्य रक्षामन्त्रिणे रिचर्ड माल्स इत्येतस्मै गार्ड ऑफ ऑनर इत्याख्यं सम्माननं प्रदत्तं गतम्। तत्रैव ऑस्ट्रेलिया रक्षामंत्री रिचर्ड माल्स इत्यसौ योद्धृस्मारकं सम्प्राप्य हुतिङ्गतेभ्यः वीरेभ्यः श्रद्धाञ्जलिं समर्पितवान्। केन्द्र प्रशासनेन विज्ञापितं यत् देशे पेट्रोल डीजल इत्येतयोः तैलेन्धनयोः अभावः कथमपि नास्ति। सहैव गृहोपयोगिनः एलपीजी इत्यस्य उत्पादनमपि आवश्यकमात्रायाम् अङ्कनस्तरे अस्ति। पेट्रोल डीजल इत्यनयोः तैलेन्धनयोः अवैधविक्रयादिक्रमम् अवरोद्धुमपि प्रशासनेन 3 दिनेषु 1300 स्थानेषु सहसान्वीक्षणं कृतमस्ति। वेस्ट एशिया क्राइसिस के बावजूद हम अपने क्रूड, नेचुरल गैस और एलपीजी की सप्लाई को मेंटेन किए हुए हैं। हमारे पास पेट्रोल और डीजल के सफिशिएंट स्टॉक्स हैं। पिछले 3 दिनों में एलपीजी से संबंधित 10 एफआईआर रजिस्टर हुई हैं और 3 लोगों को अरेस्ट किया गया है। ओएमसीज ने भी 460 एलपीजी डिस्ट्रीब्यूटर शिप्स पर सरप्राइज इंस्पेक्शंस किए हैं और 42 एलपीजी डिस्ट्रीब्यूटर्स पर पेनल्टी लगाई है। पेट्रोल और डीजल से संबंधित पिछले 3 दिनों में लगभग 1300 रेड कंडक्ट की गई हैं। 960 लीटर पेट्रोल और 2194 लीटर डीजल सीज किया गया है। 18 एफआईआर रजिस्टर हुई हैं। मार्च से लेकर अब तक लगभग 8,56,000 पीएनजी कनेक्शंस को गैसीफाई किया गया है। तत्रैव पोतपरिवहन मन्त्रालयेन विज्ञापितं यत् होर्मुज इत्यस्य पूर्वदिशि लालसागर इत्यत्र च जलपोतपरिवहन सेवा समेधिता अस्ति। मन्त्रालयेन संसूचितं यत् भारतस्य सर्वे नाविकाः सर्वथा सुरक्षिताः सन्ति इति। भारत ओमान देशयोः मिथः कॉम्प्रिहेंसिव इकोनॉमिक पार्टनरशिप एग्रीमेंट अर्थात व्यापकार्थिक सहभागितापरा सहमतिः क्रियान्विता जाता। एषा सहमतिः भारतस्य लुक वेस्ट एक्ट वेस्ट इत्येतस्याः नीतेः दिशि महत्त्वपूर्णा उपलब्धिः अस्ति। अनया हि सहमत्या न केवलम् उभयोः देशयोः मिथः व्यापारनिवेशसम्बद्धानि क्षेत्राणि प्रबलानि भविष्यन्ति। वाणिज्योद्योगमन्त्री पीयूष गोयलः अत्रावसरे प्रोक्तवान् यत् अनया सहमत्या उभयोः देशयोः आर्थिक रणनीतिकसम्बन्धाः सुदृढाः भविष्यन्ति इति।
पश्चिमबङ्गालराज्यस्य मुख्यमन्त्री शुभेन्दुः अधिकारी आरोपं ख्यापयन् उक्तवान् यत् ममता बनर्जी इत्येतस्याः प्रशासने लक्ष्मीर्भण्डार इति योजनायां व्यापकः भ्रष्टाचारः अवलोकितं गतः। मुख्यमन्त्रिणः आरोपः अस्ति यत् केवलम् अवैधप्रवेशकाः प्रत्युत आर्थिकरूपेण वञ्चितमहिलाभ्यः आवण्टितायाः अस्याः प्रशासकीययोजनायाः धनं जनपदेषु तृणमूलनेतारः व्यवस्थितरूपेण लुण्ठितवन्तः। तावत् एतस्याः कथितवञ्चनायाः निरीक्षणार्थं मुख्यमन्त्री शुभेन्दुअधिकारी SIT अर्थात् विशेषबलस्य सङ्घटनार्थं निर्देशमपि प्रदत्तवान्। भाजपा इत्येतस्य दलस्य राष्ट्रीयाध्यक्षः नितिन नवीनः नवदिल्ल्यां महत्त्वपूर्णम् उपवेशनं समाकारितवान्। उपवेशने समेषां राज्यानां प्रदेशाध्यक्षाः समागतवन्तः। अवधातव्यमस्ति यत् विगते सप्ताहे भाजपा इत्येतेन दलेन दिल्लीं पंजाब प्रदेशं समेत्य 4 राज्येषु नूतनानाम् अध्यक्षाणां नियुक्तिः कृता। समायोजिते उपवेशने संघटनस्य एतस्य दलगतां रणनीतिम् अथ नैर्वाचनिकराज्येषु सज्जताम् अभिलक्ष्य चर्चा जाता। एतेन साकमेव मोदी प्रशासनस्य 12 वर्षाणां सम्पूर्त्यवसरे कार्यक्रमाणां योजनास्वपि तत्र चर्चा सञ्जाता। भाजपादलेन केन्द्रप्रशासनस्य उपलब्धीन् समाश्रित्य नैकाः योजनाः निर्मिताः सन्ति। दलस्य वरिष्ठाः नेतारः एताः योजनाविषयकाः प्रसङ्गाः तासां लाभम् अथ प्राप्तोपलब्धीन् जनता सम्मुखम् उपस्थापयेयुः इत्यस्ति लक्ष्यम् एतस्य हि उपवेशनस्य। आगामी महाराष्ट्र विधान परिषदः निर्वाचनार्थं भाजपा इत्येतद्दलेन 16 आसनेषु 10 आसनेभ्यः अथ नागपुर विधान परिषदः निर्वाचनार्थं प्रत्याशिनां नामानि घोषितानि। तत्सम्बद्धं निर्वाचनम् अस्य मासस्य 18 दिनाङ्के निर्धारितमस्ति। अथ मतपरिणामः 22 दिनाङ्के उद्घोषितः भविष्यति। भाजपादलेन नागपुरस्य उपनिर्वाचनक्षेत्राय डॉ राजीव पोद्दार इत्यसौ प्रत्याशित्वेन उद्घोषितः। देशस्य विभिन्नेषु भागेषु ऋतुः परिवर्तमानः अस्ति। एतन्मध्ये ऋतुविज्ञानविभागेन उत्तरपश्चिमवर्तिनः भारतस्य अनेकेषु स्थानेषु झञ्झावातपरा नारङ्गवर्णीया सञ्चेतना प्रकाशिता अस्ति। तावत् 2-3 दिनेषु केरलं राज्यस्य तटं यावत् झञ्झावातः प्राप्नुयात् इत्यपि ऋतुविज्ञानविभागेन संसूचितम्। भारत इंग्लैंड इत्यनयोः देशयोः महिला क्रिकेट दलयोः मिथः त्रिस्पर्धान्वितायाः 20-20 श्रृङ्खलायाः तृतीया अन्तिमा च स्पर्धा अद्य टाण्टन् इत्यत्र जायेत। उभयोः दलयोः दृष्टिः विजयश्रियम् अवाप्तुं भवेत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।